सरसवचसाम्बीची नीचीभवन्मधुमाधुरी भरितभुवना कीर्तिर्मूर्तिर्मनोभवाजित जननी मनसो योग्यं भोग्यं ऋणां तव जायते कथमिव विना काञ्चीभूषे कटाक्षतरङ्गितं भ्रमरितसरत्कूलो नीलोत्पलप्रभयाभया नतजनतमः कण्डीतुण्डीरसीम्नि विजृम्भते अचलतपसामेकः पाकः प्रसूनसरासन प्रतिभटमनोहारी नारीकुलैकशिखामणिः मधुरवचसो मदस्मेरामतं गज गामिनः तरुणिमजुषः स्थापिच्छाभाः तमः परिबन्धनः कुचवरनताः कुर्यर्भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्चीभाजाः कपालीमहोत्सवाः कमलशुष्माक्षारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडाचूडालकुन्तलबन्धुराः रुचिररुचिभिः तापिच्छास्त्रीप्रपञ्च श्रीप्रपञ्चनसुञ्चुवः पुरविजयनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्चीलीलाविधौ कविमण्डलीवचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविधये भूयास्सुर्मे कुरङ्गविलोचनाः कुसुमविशीकारादे रक्षाणां कुतूहलविभ्रमाः कपलिततमस्काण्डः तुण्डीरमण्डलमण्डनाः सरसिजवनिसन्तानानमरुतुन्ददशेखराः नयनसरणिर्नेदीयं सः कदानुभवन्ति मे तरुणजलदश्यामाः शम्भोः तपःफलविभ्रमाः अचरममिषुं दीनं मीनध्वजस्समुखश्रिया सरसिजभुवो यानं लानं गतेन च मञ्जुना त्रिजस सदा सामन्नं खिन्नं गिरा च वितन्वती तिलकयती सा कम्पातीरं त्रिलोचनसुन्दरी जननी भुवने चक्रमेयं कियं तमने हसं कुपुरुषकरभ्रष्टे तुष्टे धनैरुदरं भरिः तरुणकरुणे तन्द्राशून्ये तरङ्गलोचने नमतिमयिते किञ्चित् काञ्चीपुरी मणिदीपिके मुनिजनमनः पेटीरत्नं स्फुरत्करुणानटी विहरणकला काञ्चीपुरीमणिभूषणं काञ्चीपुरी मणिभूषणं जगति महतो मोहाव्याधेर्नृणां परमौषधं पुरहरिदृशां साफल्यं मे पुरः परिजृम्भतां मुनिजनमो धाम्ने धाम्ने वचोमय जाह्नवी हिमगिरितट प्राग्भाराय अक्षराय परमात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचनत्रितयसरसक्रीडासौधाङ्गणाय नमो नमः